नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 38तमः श्लोकः अत्राहं पठामि। सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। अथ श्लोकस्य पदच्छेदः। सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततः युद्धाय युज्यस्व न एवं पापम् अवाप्स्यसि। अतः अन्वयः सुखदुःखे लाभालाभौ जयाजयौ समे कृत्वा ततः युद्धाय युज्यस्व एवं पापं न अवाप्स्यसि। अनन्तरमहं श्लोकस्य अस्य सारांशः पठामि, शृण्वन्तु भवन्तः। अत्र कृष्णः अर्जुनं प्रति उपदेशरूपेण एवं वदति, भो अर्जुन, सुखदुःखानि लाभनष्टानि जयपराजयाश्च मनोबुद्धिशरीराणां तलेषु सन्तीति विचार्य त्वं सन्नद्धो भव। यदि त्वम् इत्थं चिन्तयसि तर्हि पापफलानि च न अनुभवेः। धन्यवादः।